वेदसे गुणवामसो मम राति यतो निदहाति वेदः सनप्रसति दुर्गान् विश्वानावेव सिन्धुन् दुहिताग्निः कामग्निवर्णान् तपसा ज्वलन्तीं वैलोचनीं कर्म फलेषु दुष्कामान् दुर्गान् देवीं शरणमहं तपस्ये तरसि तरसे नमः अग्नि सम्पारया लभ्यो अस्मान् स्वस्तिभिरपि दुर्गाणि विश्वा पूज्य पृथ्वी बहुला पूर्वी भव लोकायतनयाय संयोग विश्वानि नो दुर्गः जातरे तस्मिन् भिन्ननावासुरितापर्ति अग्ने अस्थिदन्मनसा गृहानो ृतनाजितपुंसः मानमुग्रमग्निकुम्भुवेम परमात्मधस्मापर्षदति दुर्गाणि विश्वा कामद्देवो अधिपुरिताग्निः प्रश्नोऽपि समीर्यो अध्वरेषु समाच्यो कार्णव्यस्य पाञ्चाग्ने तनुवन्तिक्षयस्वात्मभ्यं च सौभगमाय दत्त गोभिर्युष्टमयुजो निवृत्तन्तमेकेन्द्रविष्णोदनुसञ्चरेम नाकस्य पृष्ठमपि सम्बता नो वैष्णवी लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिष्टचोदयात् ॐ शान्तिः।